श्रीगणेशाय नमः। श्री सांब सदाशिवाय नमः। अथ रुद्रीपाठः। अथ ध्यानम्। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमो नमः शङ्करपार्वतीभ्यां भगवते श्री उमामहेश्वराभ्यां नमः। अथ षडङ्गन्यासः। हरिः ॐ मनोजूतृजुखता माजस्य बृहस्पतिर्यज्ञमिमं तनोत्वरिष्टं यज्ञगुंसमिमं दधातु विश्वे देवासैहमादयन्तामों प्रतिष्ठ। ॐ हृदयाय नमः। ॐ अबोध्यग्निः शमिदा जनानां प्रतिधेनुमिवायति मुखासम् जह्वा इव प्रवयामुज्जिहानाः प्रभानवः सिस्रते नाकमच्छ। ॐ शिरसे स्वाहा। ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृतया जातमग्निं कविगुं सम्राजमतिथिं जनानामासन्न पात्रं जनयन्त देवाः। ॐ शिखायै वसठ। ॐ मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजा मृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वा नुदेवा मदन्तु। ॐ कवचाय हुम। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात् सम्बाहुभ्यान्धमति सम्पतत्रैर्द्यावा भूमि जनयन् देव एकः। ॐ नेत्रत्रयाय बौषठ। ॐ मानस्तोकेतनये मान आयुखिमानो गोकुमानो अश्वेखुरीरिखः मानो वीरानुद्रभामिनो वधीरः विखमन्तः सदमित्वा हवामहे। ॐ अस्त्राय फट्। ध्यानम्। ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृतिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं श्रीशाम्ब सदाशिवाय नमः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्म गायत्री त्रिष्टुप्जगत्यनुष्टुप् पङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः संयन्तु त्वा द्विपदाजाश्च चतुष्पदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सछन्दाः सूचिभिः संयन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरेरथियो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु। जेन कर्माण्यपशो मनीखिणो यज्ञे कृण्वन्ति विदथे खुधीराः यदपूर्वं यक्ष्यमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। जेनेदं भूतं भुवनं भविष्यत्परग्रहीतममृतेन सर्वं जेन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। जस्मिन् ऋचः सामजजोगुंकि जस्मिन् प्रतिष्ठिता रथना भाविबाराः जस्मिश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथिरस्वान्निव जन्मनुख्याने नीयते भीशुभ्रवार्जिन इव हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ
सहस्रसेरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वात् अतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो जदन्ये नातिरोहति एतावानस्य महिमातो ज्यायास्य पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोषेहा भवत् पुनः ततो बिख्वं व्यक्रामसा सनानसने अभि ततो विराड जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रकदाज्यम् पशुंस्तांसक्रे वायव्यानारण्याग्राम्याश्चजे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्माद्दस्वा अजायन्त जे केचो भयादतः गावोह जग्गिरे तस्मात् अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुखं व्यदधुः कदिधाभ्य कल्पयन् मुखं किमस्यासीत् किं बाहू किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशीष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोषासीदाज्यं ग्रीष्म इधमः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा जदज्ञन्तन्वानान् अबध्नन् पुरुखं पशुं जदनेन जदनेमयजन्त देवास्तानि धर्माणि प्रथमा न्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसास्य विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमशः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् यस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्चते लक्ष्मीश्च पत्न्यां बहुरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाण मुम्म इखाण सर्वलोकम् इखाण हरि ओम आसुः सिसानो प्रखभो न भीमो घनाघनः क्षोभणस्य रेखणीनाम संक्रन्दनो निमिख एकवीरः शतगुं सेना अजयत्साकमिन्द्रः संक्रन्दनेना निमिखेण जिष्णुना युत्कारेण दुश्चवनेन धिष्णुना तदिन्द्रेण जयतत सहध्वं युधो न रैख्वस्तेन विष्णा सैख्वस्तैः सनिखङ्गिभ्रिवसी सगुंसृष्टा सयुध इन्द्रो गणेन सगुंसृष्टजित्सोमपाबाहु सर्दुग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयार्थेन रक्षो हामित्रा अपबाधमानः प्रभञ्जत्सेनाः प्रमिणो युधा चैर्नस्माकमेत्य वितारथानां बलविज्ञायस्थविरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्ररथमादिष्टगोवित गोत्रभिदङ्गोविदं भद्रबाहुञ्जयन्तमज्ञ प्रमणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुंरभध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुश्यवनः प्रतनाखाड्डयुध्योष्माकगुं सेना आवतु प्रियोत्सो इन्द्र आसान्नेता बृहस्पतिर्दक्षिणाजज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुता गुं सर्दग्रह्म महामनसां भुवनच्यवानां घोखो देवानां जयतामुदस्थात् उद्धरेखयमघवन्नायुधानुसत्तुनां मामकानां मना गुंसि उद्वृत्तहन्वाजिनान्वाजिनान्युद्रथानां जयतां जन्तु घोखाः अस्माकमिन्द्रः समृते खुद्दजे स्वस्माकं जा इखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तस्मा उदेवा अवता हवेखु अमीखाञ्चित्तं प्रतिलोभयन्ति ग्रहाणां ज्ञानप्ये परेहि
अभिप्रेहि निर्दह हर्षशोके रन्धेनामित्रास्तमसा ससन्ताम् अवसृष्टा परापत सर्वे ब्रह्मसगुंसिते गच्छान् मित्रान् प्रवृद्धसुमामीखा कञ्चनोचिकः प्रेता जयतान् इन्द्रो वः सर्मजच्छतु उग्रावः सन्तु बाहवो नाधृष्या यथा सत असौजासेनामरुतः परेषामभ्येतिन ओजसा स्पर्धमाना ताङ्गू हततमसा बव्रतेन जथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमाराविशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः सर्मजच्छतु विश्वाहा सर्मजच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वा नु देवा मदन्तु हरिः ओम् बिभ्राट् बृहत्पिबतु सौम्यं मध्वायुर्ददज्ञपता बभिहृतं वातजूतोजो अभिरक्षतित्मना प्रजाः पुपोखपुरुधा विराजति उद्युत्तञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेनापावकक्षशाभुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि देभ्यावद्वर्जु आगतगुंरथेन सूर्यत्वचा मध्वाजज्ञगुं समञ्जाथे तं प्रज्ञथा यम्बेनश्चित्रं देवानां तं प्रज्ञथा पूर्वथा विश्वथेमथा ज्येष्ठदातिम्बरिः खदगुं स्वर्विदं प्रतीचीनं व्रजनन्दोहसे धुनिमासुञ्जयन्तमनुया सुवर्धसे अयम्बेनश्चोदयत्कृष्णिगर्भात् ज्योतिर्जरायुरजसो विमाने इममपागुं संगमे सूर्यस्य सुषुन्विप्रामतिभिर्हन्ति चित्रं देवानामुदगाद्धनीकञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्तुखश्च आन इडाभिर्विदथे कुसुसस्ति विश्वानरः सविता देव एतु अपि यथा जुवानो मत्सथानो विश्वं जगदभिवित्वे मनीखा जददकच्चवृत्रहन्नुदगा अभिसूर्य सर्वन्तदिन्द्रतेवसे तरणुसदरसतो ज्योतिष्कृतसि सूर्य विश्वमाभासि रोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततगुं संजभार यद्येदयुक्तहरितः सदस्तादाद्रात्रिवासस्तनुतैषिमस्मै तन्मित्रस्य वरुणस्याविचक्षे सूर्यो रूपं कृणुतेद्योरुपस्थे अनन्तमन्यदृशदशपाजः कृष्णमन्यद्धरितः संभरन्ति बणमहा असि सूर्यबडादित्यमहा असि महस्ते सतो महिमापनस्य ते धादेव महा असि बट सूर्य सर्वसा महा असि सत्रादेव महा असि मनः देवानां सूर्यः पुरोहितो विज्योतिरदाभ्यम् श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्ष्यत वसूनि जाते जन्मान ओजसा प्रतिभागन्नदीधिम् अधिया देवा उदिता सूर्यस्य निर्गुंहसः विवृता निर्वद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धु पृथ्वी उतद्यौहौ आकृष्णेन रजसा वर्तमानो निवेशयन्मृतन्मृतञ्च हिरण्येन सविता रथेन देवो जातिभुवनानि पश्यन् हरिः ओम् ॐ भूः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वा सन्तमयागिरिसन्ताभिचाकसीः जामिकुं गिरिसन्तहस्ते विभर्सस्तवे शिवाङ्गिरित्रताङ्कुर्माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वाग्गिरिसाक्षा बदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अद्यवोचदधिवक्ता प्रथमो देव्योऽभिकक अहिश्च सर्वाञ्जं भयस्सर्वाश्जातु धान्योद्धराचिः परासुव असौ जस्ताम्रो अरुण उत वप्रुः सुमङ्गलः ये चैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रसो वैखागुं हेड ईमहे असौ जो वत्सर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपादृशन्न दृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौ जे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जाम् जास्सते हस्त इखवः पराता भगवो वप विज्यन्धनुः कपर्दिनो विसल्यो बाणवा उत अनेसन्यस्य जा इखव आभुरस्य निखङ्गदिः जाते हेत्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्म्या परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तु विश्वतः अथौज इखुदिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षसते खुदे निसीर्य सल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानोक्षन्तमुतमानोक्षितं मानो बधीः पितरं मोदमातरं मानः प्रियास्तन्नो रुद्ररिरिकः मानस्तोकेतन ये मान आयुखिमानो गोकुमानो अश्वेखुरीरिकः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे
नमो हिरण्यबाहवे सेनान्ये दिशांच पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्वकीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बबलुसाय व्याधिने नानां पतये नमो नमो भवष्यहेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवष्कृताय औषधीनां पतये नमो नमो मन्त्रिणे वारिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नायतया धावते सत्त्वनां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निखङ्गिण इकुदिमते तस्कराणां पतये नमो नमः स्त्रिकायभ्यो जिघागुंसद्भ्यो मुसृणतां पतये नमो नमो सीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इकुमद्भ्यो धन्वायिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो षद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धाद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नमः आव्याधिनीभ्यो विदन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो ग्रत्सेभ्यो ग्रत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः करमारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयोभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च स्थिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीडुष्टमाय च खुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च बर्हीयसे च नमो वृद्ध्याय च सवृधे च नमो ज्ञाय च प्रथमाय च नमः आसवे चाजिराय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्म्याय चावस्वन्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगलिभ्याय च नमो जघन्याय च बुधन्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय चावसान्याय च नमः ऊर्वर्जाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः स्रवाय च प्रतिसर्वाय च नमः आसुकेणाय चासुरथाय च नमः सूराय चाबभेदिने च नमो विल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दोन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे च खुदिमते च नमस्तीक्ष्णे शवे चायुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कूल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च आवट्याय च नमो विघ्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेक्ष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः सस्फ्याय च फेन्याय च नमः सिकत्याय च प्रभाजाय च नमः किगुंसिलाय च क्षणाय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रवथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेख्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुष्क्याय च हृत्याय च नमः पागुंसभ्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरुमाणाय चाभिघ्नते च नमः
आखिदते च प्रखिदते च नमः इगुकिद्भ्यो धनुष्किद्भ्यश्च वो नमो नमो वह किरिकेभ्यो देवानां गुंहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नम आनिर्हतेभ्यः द्रापे अंधसस्पदे दरिद्र नीललोहित आसां प्रजानां मेषां पशूनामाभेर्माङ्रोन्मोचनः किञ्चनाममत इमा रुद्राय तवशे कपर्दिने क्षयद्वीराय प्रभ्रामहे मतिः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनोः शिवा विश्वाहा भेखजी शिवारुतस्य भेखजी तया नो मृडजीवसे परिणो रुद्रस्य हे तिर्मृणुक्तपरितेकस्य दुर्मतिर्घायोः अवस्थिरामगवद्वस्तनुखवीडवस्तोकायतन याय मृड मे दुष्टमशिवतमशिवो नः शुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वशान आचर पिनाकं विप्रदागहि विकिरिद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुं हेतयो न्यमस्मिन्युपन्तु ताः सहस्राणि सहस्रो बाह्वोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि असंख्याता सहस्राणि जे रुद्रादिभूम्यां तेखागुं सहस्रजोजने बधन्वानि तन्मसि अस्मिन् महत्यर्णवे अंतरिक्षे भवा अधि तेखागुं सहस्रजोजने बधन्वानि तन्मसि नीलग्रीवाः स्तिकण्ठा दिवगुं रुद्रा उपस्थिताः तेखागुं सहस्रजोजने वधन्वानि तन्मसि नीलग्रीवाः स्तिकण्ठाः सर्वा अध क्षमाचराः तेखागुं सहस्रजोजने वधन्वानि तन्मसि जे वृक्षे कुशस्पिञ्जरा नीलग्रीवा विलोहिताः तेखागुं सहस्रजोजने वधन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः तेखागुं सहस्रजोजने वधन्वानि तन्मसि जे पथां पथि रक्षय ऐलवृधा आयुरुधः तेखागुं सहस्रजोजने वधन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रिकाहस्तानि खङ्गिणः तेखागुं सहस्रजोजने वधन्वानि तन्मसि जेन्नेखु विदन्ति पात्रेखु पिबतो जनान्न तेखागुं सहस्रजोजने वधन्वानि तन्मसि ज एतावन्तस्य भूयागुंसस्य दिशो रुद्रावितस्थिरे तेखागुं सहस्रजोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिविजेखाम्बरखिमिकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिखमोजस्तनो द्वेष्टितमेखान्यम्बे ददमः नमोऽस्तु रुद्रेभ्यो जे अन्तरिक्षे जेखाम्बातेखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिखमोजस्तनो द्वेष्टितमेखान्यम्बे ददमः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखामन्नमिखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिखमोजस्तनो द्वेष्टितमेखान्यम्बे ददमः ओम स्वाहा ओम भुवः ओम भूः हरिः ओम वयगुं सोमवृते तव वनस्तनोखुवृतः प्रजावन्तः सचेमहि ऐखते रुद्रभागः सहस्वस्राम्बिकया तञ्जुखस्वस्वा ऐखते रुद्रभाग आकुस्ते पशुः अवरुद्रमदीमहजवदेव त्र्यम्बकं यथानुवसससिरदधानः श्रेयसस्कृत्यथानो व्यवसाययात् भेखजमसि भेखजङ्गवे स्वायपुरुखाय भेखजं सुखं मेघाय मेष्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं प्रतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मूज्वतोतिः अवततधन्वापि नाकावशः कृत्तिवासा अहिगुंसन्नः शिवोतिः त्रायुखञ्जमदग्नेः कश्यपश्य त्रायुखम् यद्देवे कुत्र्यायुखं तन्नो अस्तु त्रायुखम् शिवो नामाशिस्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखे नाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ओम उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च सास उमाश्चाभ्युगवाच विक्षिपः स्वाहा अग्निगुंहृदयेनासनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवञ्चकना सर्वमतश्नाभ्यामीशानमन्युना महादेवमन्तः परिशब्देनोग्रं देवं वनिष्ठुना वसिष्ठहनुः सिंगीनिकोश्याभ्याम् उग्रं लोहितेन मित्रगुं सौर्वृत्तेन रुद्रं दौर्वृत्तेनेन्द्रं पक्रीडेन मरुतो बलेन शाद्यान् प्रमुदा भवस्य कण्ठ्यगुं दृश्यान्तः पार्श्व्यमहादेवस्य जत्किच्छर्वस्य वनिष्ठुः पशुपतेः पुरीतत लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा
मागुंशेभ्यः स्वाहा मागुंशेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा स्तभ्यः स्वाहा मजभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा वियासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निष्कृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथ्वीभ्याङ्गुं स्वाहा हरि ओम वाजश्च मे प्रसवश्च मे प्रियतिश्च मे प्रशितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रुवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जदनेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे शुश्च मे चित्तञ्च मे आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे जदनेन कल्पन्ताम् ओजश्च मे सहश्च मे आत्मा च मे तनुश्च मे सर्म च मे वर्म च मे अङ्गानि च मे स्थीनि च मे परोगुंखि च मे शरीराणि च मे आयुश्च मे जरा च मे ददनेन कल्पन्ताम् ज्येष्ठञ्च मे आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे बर्हिमा च मे द्राघिमा च मे वृद्धञ्च मे वृद्धिश्च मे जदनेन कल्पन्ताम् सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे विश्वञ्च मे महश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिख्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे जदनेन कल्पन्ताम् ऋतञ्च मे अमृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्तञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सुखा च मे सुदिनञ्च मे जदनेन कल्पन्ताम् जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मे जदनेन कल्पन्ताम् सञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणञ्च मे भद्रञ्च मे श्रेयश्च मे वसीयश्च मे यशश्च मे जदनेन कल्पन्ताम् ऊर्क च मे सुनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधुश्च मे सग्धिश्च मे सपीतिश्च मे कृष्टिश्च मे वृषिश्च मे जयत्रञ्च मे औद्भिद्यञ्च मे जदनेन कल्पन्ताम् रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे पूर्णञ्च मे पूर्णतरञ्च मे कुयवञ्च मे चितञ्च मे नञ्च मे छुच्च मे जदनेन कल्पन्ताम् वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगञ्च मे सुपथ्यञ्च मृद्धञ्च मृद्धिश्च मे कृप्तञ्च मे कृप्तिश्च मे मतिश्च मे सुमतिश्च मे जदनेन कल्पन्ताम् व्रीहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खलवाश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जदनेन कल्पन्ताम् अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्यामञ्च मे लोहञ्च मे शीसञ्च मे त्रपुच मे जदनेन कल्पन्ताम् अग्निश्च मे आपश्च मे वीरुधश्च मे औषधयश्च मे कृष्टपच्याश्च मे कृष्टपच्याश्च मे ग्राम्याश्च मे पशुव आरण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे जदनेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे रथश्च मे एमश्च मे इतिया च मे गतिश्च मे जदनेन कल्पन्ताम् अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूखा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे जदनेन कल्पन्ताम् मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जदनेन कल्पन्ताम् पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे समा च मे इन्द्रश्च मे नक्षत्राणि च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे जदनेन कल्पन्ताम् अगुंसुश्च मे रश्मिश्च मे ताभ्यश्च मे धिपतिश्च मे उपागुंसुश्च मे अन्तर्जामश्च मे ऐन्द्रवायवश्च मे मैत्रा वरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जदनेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्पतीयाश्च मे निष्केवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पाक्नीवतश्च मे हार्योजनश्च मे जदनेन कल्पन्ताम् सुर्चश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिकवणे च मे पूतभृच्च मे आधवनीयश्च मे वेदिश्च मे बर्हिश्च मे बभृतश्च मे श्वगाकारश्च मे जदनेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे कश्च
मेघश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथ्वी च मे दितिश्च मे दितिश्च मे द्यौश्च मे गुलयः सक्करयो दिशश्च मे जदनेन कल्पन्ताम् वृतञ्च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वष्टिवे बृहद्रथन्तरे च मे जदनेन कल्पन्ताम् एका च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च मे एकादश च मे एकादश च मे त्रयोदश च मे त्रयोदश च मे पंचदश च मे पंचदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च मे एकविंशतिश्च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पंचविंशतिश्च मे पंचविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे एकत्रिंशश्च मे त्रियस्त्रिंशश्च मे जदनेन कल्पन्ताम् चतस्रश्च मे टौश्च मे टौश्च मे द्वादशश्च मे द्वादशश्च मे षोडशश्च मे षोडशश्च मे विंशतिश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे द्वात्रिंशश्च मे खत्रिंशश्च मे खत्रिंशश्च मे चत्वारिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे जदनेन कल्पन्ताम् त्र्यविश्च मे त्र्यवीच मे द्वितीयवाच्च मे द्वितीयोहि च मे पंचाविश्च मे पंचावी च मे त्रिवत्सश्च मे त्रिवत्साश्च मे तुर्जवाच्च मे तुर्जोहि च मे जदनेन कल्पन्ताम् पष्टवाच्च मे पष्टोहि च मोक्षा च मे वसा च मे ऋषभश्च मे बेहश्च मे नडवाश्च मे धेनुश्च मे जदनेन कल्पन्ताम् वाजाय स्वाहा प्रशवाय स्वाहा पिजाय स्वाहा कृतवे स्वाहा वशवे स्वाहा हरपतये स्वाहा हे मुग्धाय स्वाहा मुग्धाय वेनगुंसिनाय स्वाहा विनगुंसिन आन्त्यायनाय स्वाहा आन्त्याय भवनाय स्वाहा भुवनस्य पतये स्वाहा धिपतये स्वाहा प्रजापतये स्वाहा इयन्ते राणमित्रा यजन्ता सजमन ऊर्जे त्वा वृष्टे त्वां प्रजानां त्वाधिपत्याय आयुर्जज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां पुंस्रोत्रं यज्ञेन कल्पतां वाग्यज्ञेन कल्पतां मनोयज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां ब्रह्मा यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पतां गुंस्वर्यज्ञेन कल्पतां पृष्ठं यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां स्तोमश्च जजुश्च ऋक्चसाम च बृहच्च रथन्तरञ्च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूमवेत् स्वाहा हरिः ॐ ऋचं वाचं प्रपद्ये मनो जजुः प्रपद्ये शाम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुको हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नश्चित्रया भुवदूती सदा वृधः सखा कया सचिष्टया वृता कस्त्वा सत्यो मदानामगुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभीखुणः सखीनामविता चरित्रिणां सतं भवास्यूतिभिः कया त्वन्न ऊत्याभिप्रवन्दसे बृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे शञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिकृतदेवः पर्जन्यो अभिवर्खतु अहानि सम्भवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारात हव्या सन्न इन्द्रापूखणा वाजसातौ शमिन्द्रा सोमा सुविताय संजोः सन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथिविनो भवान्क्षरान्निवेशनि यच्छानः सर्मसप्रथाः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातनः महेरणाय चक्षसे यो वः शिवतमोरसस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवो जस्य छयाय जिन्वथ
आपो जनजथा च नः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्रिगुंहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्ष्यन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्ष्यामहे धृते द्रिगुंहमा जोक्ते सन्दृशजीव्या संजोक्ते सन्दृशजीव्या सम्म नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्पत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैत्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान आप औषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जो अस्मान् द्वेष्टियं च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम सरदः सतं जीवेम सरदः सतगुं शृणुयाम सरदः सतं पब्रवाम सरदः सतमदीनाः श्याम सरदः सतं भूयश्च सरदः सतात्त हरि ओम स्वस्ति न इंद्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय औषधीकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओम विष्णोरराटमशि विष्णोः स्नप्थेस्तो विष्णोः शूरशि विष्णो ध्रुवोशि वैष्णवशि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम ओम शिवो नामासि स्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसेः निवर्तयाम्यायुखे नाद्याय प्रजननाय्यराय स्पोखाय सुप्रजास्त्वाय सुबीर्याय ओम विश्वानि देव शवितर्दुरितानि पराशुव जद्भद्रं तन्नयाशुव ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओम सर्वेखां वा एकवेदानां गुंरसो यस्साम सर्वेखां मे वैनवेदवेदानां गुंरसेनाभिकिञ्चति ओम शान्तिः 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 सुशान्तिर्भवतु सर्वा अरिष्ट सुशान्तिर्भवतु ओम श्री शाम्ब सदाशिवाय नमः नमः पार्वतीपतये हर हर महादेव यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर अनेन कृतेन रुद्रीपाठसहित रुद्राभिषेककर्मणा श्री भवानी शंकर महारुद्रः प्रियतां न मम प्रसन्ना भव वरदा भव श्री सांब सदाशिवार्पणमस्तु हर हर महादेव हर हर महादेव हर हर महादेव अथ उत्तरन्यासः हरि ओम मनोज्योतिर्जुषतामाजस्य बृहस्पतिर्जग्यमिमं तन्नो त्वरिष्टं यज्ञगुं समिमं दधातु विश्वे देवासह्यहमादयन्तामों प्रतिष्ठ ओम हृदयाय नमः ओम अबोध्यग्निः शमिधा जनानां प्रतिधेनुमिवायति मुखासम्म जिह्वा इव प्रवयामुज्जिहानाः प्रभानवः शिश्रते नाकमच्छ ओम शिरसे स्वाहा ओम मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृतया जातमग्निं कविगुं
सवितुं सम्राजमतिथिञ्जनानामासन्न पात्रं जनयन्त देवाः ॐ शिखायै वषठ ॐ मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तु ॐ कवचाय हुम ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतश्पात् शम्बाहुविहां धमति सम्पतत्रैर्द्यावा भूमिजनयन् देव एकः ॐ नेत्रत्रयाय वौषठ ॐ मानस्तोकेतनये मान आयुखिमानो गोखुमानो अस्वैखुरीरिखः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे ॐ अस्त्राय फट् ध्यानम् ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्यं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं भगवते श्री सांब सदाशिवाय नमः। हर हर महादेव हर हर महादेव। ओम।